श्री गुरुभ्यो नमः। हरिः ओम। अजस्र योग पीठ पर और संस्कृत प्रधीश यूट्यूब चैनल पे आप सभी का स्वागत है, अभिनंदन है। आज वेदांत का जो प्रकरण ग्रंथ है, वेदांत सार, उसका शुभारंभ होगा और यथामति निरूपण करने का प्रयत्न करूंगा। तो सबसे पहले मंगलाचरण से शुरुआत करते हैं। कस्यापि ग्रंथस्य आरंभणार्थं सर्वप्रथमम् अस्माभिः मंगलम् आचर्यते। मंगल आचरणस्य कारणं किमित्युक्ते ग्रंथस्य निर्विघ्न परिसमाप्त्यर्थम् इत्यर्थः। ग्रंथस्य नाम वेदान्तसारः। अयं ग्रन्थः वेदान्तस्य प्रकरण ग्रंथो वर्तते इति। अस्य कर्ता सदानंद जी इति। ते मंगलमाचरन्ति एवं अखंडं सच्चिदानंदं अवाङ्मनसगोचरम् आत्मानमखिलाधारम् आश्रयेभीष्टसिद्धये। ये ग्रंथ का मंगल था। इदानीं पदविभागः क्रियते। कथमित्युक्ते अखंडं सच्चिदानंदम् अवाङ्मनसगोचरम् आत्मानम् अखिलाधारम् आश्रयेभीष्टसिद्धये इति पदविभागः। तत्र इदानीम् अन्वयः एवं वर्तते। अहं तत्र अहमिति पदम् अध्याहर्तव्यम्। अहमित्यनेन सदानंद ग्रंथकर्तुः ग्रहणं भवति। ते स्वात्मानम् अहमित्यनेन वदन्ति। अभीष्टसिद्धये अखंडं सच्चिदानंदम् अवाङ्मनसगोचरम् अखिलाधारम् आत्मानम् आश्रये इति अन्वयः। इदानीं तत्र दलचिन्ता क्रियते। प्रत्येकस्यापि दलस्य अर्थः कः, किम् औचित्यम् इति विचार्यते। इदानीम् अत्र अभीष्टसिद्धये इति उक्तम्। अभीष्टं नाम किम् इति प्रथमम् अस्माभिः ज्ञातव्यम्। अभि उपसर्गपूर्वकम् इष्टं यत् वर्तते, यत् अस्माभिः प्राप्तुम् इष्टं भवति, तद् अभीष्टम् इत्यनेन कथ्यते। अत्र अभीष्टं किमित्युक्ते ग्रन्थस्य निर्विघ्नतया समाप्तिरेव अत्र इष्टम्, अभीष्टम्। विद्वद्मनोरंजन टीकानुसारम् अत्र निःश्रेयसस्य सिद्ध्यर्थम्, निःश्रेयसस्य प्राप्त्यर्थम् अत्र अभीष्टम् इत्यनेन उपदिश्यते। निःश्रेयसं नाम मोक्षः, कैवल्यम्। मोक्षप्राप्त्यर्थम् अत्र मंगलं क्रियते।
अभीष्टस्य सिद्ध्यर्थम। तर्हि अभीष्टम इत्यनेन अत्र ग्रन्थस्य निर्विघ्न परिसमाप्त्यर्थम अथवा यः मुमुक्षु अस्ति सः वेदांत ज्ञानेन, वेदांत ज्ञानम इत्युक्ते ब्रह्मज्ञानम, ब्रह्मज्ञानेन सः स्वात्मानं ब्रह्मणि लीनं कर्तुमिच्छति, ब्रह्मभावं प्राप्तुमिच्छति इति अत्र अभीष्टमित्यस्य अर्थः। सिद्धये प्राप्त्यर्थम् इत्यर्थः। अत्र अखण्डमित्युक्तं, न खण्डम् अखण्डम्, अद्वैतम् इत्यर्थः। द्वैतभावरहितम्, सजातीय विजातीय स्वगत भेद शून्यत्वमिति अखण्डत्वम् इत्यस्य अर्थः। सच्चिदानन्दम्, सच्चिदानन्दम्, अत्र सत् चित् आनन्दम् पदत्रयं वर्तते। अतः अत्र उच्यते सर्वदा, सदा सर्वदापि विद्यमानत्वं सर्वत्र। तर्कसंग्रहे उच्यते खलु विभु इति, विभु इत्यनेन सर्वत्र विद्यमानः। नास्ति तादृशः लोकः स्थानं यत्र च तस्य सत्ता नास्ति, तदेव विभु इति उच्यते। अतः सर्वदा विद्यमानं स्वप्रकाश चैतन्यं च यः वर्तते तद् सच्चिदानंद इत्यनेन उच्यते। अत्र सत् चित् आनंद इति पदत्रयं वर्तते। सत् इत्यनेन किं, चित् इत्यनेन किम् अभिप्रायः, अपि च आनंद इत्यनेन कोऽभिप्रायः इति इदानीं विचार्यते। त्रयाणामपि शब्दानां त्रिकालाबाध्यत्वम्, अर्थात भूत भविष्य वर्तमान इति त्रिषु कालेष्वपि यस्य बाधो न भवति तादृशः सच्चिदानन्दः। त्रिकालाबाधित्वं, त्रिषु कालेषु केनापि कालेन बाधो न भवति। किसी भी वर्तमान, भविष्य काल, भूतकाल, तीनों कालों में कहीं भी जिसका बाध नहीं हो सकता, वो सच्चिदानंद इस पद से हमें ज्ञात होता है। और सच्चिदानंद जो त्रिषु कालेषु यस्य बाधो न भवति तादृशः एकमात्र वस्तु वर्तते, एकम एव तद् किं ब्रह्म। तस्य ब्रह्मणः एव त्रिकालाबाधत्वं वर्तते। तत्र सत्तात्रयम् उच्यते, प्रातिभासिकी सत्ता, व्यावहारिकी सत्ता, पारमार्थिकी सत्ता च। अत्र ब्रह्मणः कीदृशी सत्ता वर्तते इत्युक्ते पारमार्थिकी या सत्ता सा ब्रह्मणः ब्रह्म भिन्नं सर्वं चराचर जगत व्यावहारिकी अथवा प्रातिभासिकी सत्तायाम् अंतर्भावो भवति। इदानीं ब्रह्मणः तु पारमार्थिकी सत्ता, अविद्याकार्यत्वात् प्रातिभासिकी तथा व्यावहारिकी सत्तयोः मिथ्यात्वम्। इदानीं तर्हि चित् इत्यनेन किं, सद् इत्यनेन इत्युक्ते त्रिकालाबाध्यत्वं यस्य वर्तते, सदा सर्वदापि चैतन्यरूपं यत् तद् सद् इत्यनेन सर्वदा विद्यमानत्वं सत्। चित् इत्यनेन उच्यते ब्रह्मणः चैतन्यरूपं,
चिन्मात्रम यदुच्यते तदेव अत्र ब्रह्मणः चैतन्य रूपम ज्ञान रूपम स्वयं प्रकाशः। नैयायिकानां मते तु आत्मा गुणत्वेन स्वीक्रियते, परन्तु अत्र आत्मनः चैतन्य रूपत्वम् उक्तम्। यदि आत्मनः चैतन्य रूपत्वं न उच्यते तदानीम् आत्मनः जडत्वापत्तिर्भवेत्। इत्यतः अत्र चैतन्यम् आत्मा चैतन्य स्वरूपम् इति उच्यते। अत्र ब्रह्मणः अपि आनंद स्वरूपत्वम् उक्तमस्ति। वेदांत मते आत्मनः आनंद स्वरूपत्वम् उक्तम्। अतः सर्वेपि बुद्धजीविनः तस्य आनन्दस्य प्राप्त्यर्थमेव सर्वदापि प्रयत्नमाणाः सदा सर्वदापि भवन्ति तस्य आनन्दस्य प्राप्त्यर्थम्। अतः अत्र सच्चिदानंद सच्चिद आनंद इति पदेन सच्चिदानन्दस्य विषय उक्तम्। अवाङ्मनसगोचरम् वयम् अन्वयक्रमेण गच्छन्तः स्मः। अग्रिम पदं वर्तते अवाङ्मनसगोचरम्। वाक्च मनश्च वाक् मनसि तयोः गोचरः वाङ्मनसगोचरः। न वाङ्मनसगोचरः अवाङ्मनसगोचरः तम् अवाङ्मनसगोचरं सच्चिदानन्दम् इति अर्थः। अत्र अवाङ्मनसगोचरः इत्यनेन किं तात्पर्यम् इत्युक्ते यस्य विषये मनः चिन्तयितुं न शक्नोति, यच्च अचिन्त्यं वर्तते, वाणी यस्य विषये कथयितुं न शक्नोति, यच्च अनिर्वचनीयम् इत्युक्तम्। अर्थात् इन्द्रिय अगम्यम्, इन्द्रियैः प्राप्तुं न शक्यते। यथा भूतले विद्यमानस्य घटस्य ग्रहणं कथं भवति इत्युक्ते चक्षुरिन्द्रिय सन्निकर्षेण। यदा चक्षुरिन्द्रियं विषयदेशं गच्छति, घटदेशं घटं पश्यति, तदानीं तस्य ग्रहणं चक्षुरिन्द्रिय सन्निकर्षेण भवति। परन्तु अत्र तादृशं ग्रहणं ब्रह्मणः न वर्तते। अतः तस्य विशेषणम् अवाङ्मनसगोचरम्, अचिन्त्यम् अनिर्वचनीयम् इति। एवम् अत्र अखिलाधारम् इत्युक्तम्। अखिलाधारम् अखिलस्य स्थावरस्य स्थावर जंगम प्रपंचस्य चराचरस्य सर्वस्य यत् आधारभूतं वर्तते ब्रह्म, यश्च सृष्टिस्थिति लय कारणं वर्तते, तादृशम् अखिलाधारम्, अखिलस्य जगतः आधारभूतम् अखिलाधारम् इत्यनेन उक्तम्। आत्मानम् अखिलाधारम्। एतावता किं जातम् इत्युक्ते अखण्डं सच्चिदानन्दम् अवाङ्मनसगोचरम् अखिलाधारम् आत्मानम् आश्रये। अत्र आत्मानम् आत्मानमित्यनेन न जीवात्मनः ग्रहणम् अपितु ब्रह्मणः एव ग्रहणं भवति यत्र। यतोहि अखण्डं सच्चिदानन्दम् अखिलाधारम् अवाङ्मनसगोचरम् इति सर्वमपि ब्रह्मणः एव विशेषणं, न तु जीवस्य भवितुमर्हति। इत्यनेन अत्र आत्मानमित्यनेन न जीवात्मनः ग्रहणम् अपितु ब्रह्मणः एव ग्रहणं भवति। आश्रये एतादृशलक्षणयुक्तस्य ब्रह्मणः आश्रयं गच्छामि, आश्रयं भजामि।
ब्रह्म भावमेव प्राप्नोमि एकत्वेन प्रतिपद्ये इति उच्यते। अतः अखंडम सच्चिदानंदम अवाङ्मनसगोचरम अखिलाधारम आत्मानम अभीष्ट सिद्धये अहम सदानंदः एकत्वेन प्रतिपद्ये तम ब्रह्म भावं प्राप्नोमि इति अत्र अर्थः। अत्र एकः विषयः वर्तते, अविषयस्य आत्मनः प्रतिपत्त्यर्थ सिद्धये अखिलाधारम् उक्तम्। तर्हि प्रतिपत्ति विषयत्वेन यदि प्रतिपत्ति स्वीक्रियते तर्हि सः तस्य दृश्यत्वापत्तिर्भवति। दृश्यत्वापत्ति आशंकायाः निरासार्थमत्र अवाङ्मनसगोचरम् इत्युक्तम्। अर्थात् सः केनापि इन्द्रियेण कथमपि दृश्यत्वं तस्य न भवति, द्रष्टुं न शक्यते। अतः दृश्यत्वापत्तिशंका निवारणार्थमत्र अवाङ्मनसगोचरम् इति पदं योजितम्। इदानीं च ब्रह्मणः जगत्कारणत्वे अखिलाधारम् इत्युक्तं। ब्रह्म अखिलाधारम् अर्थात् चराचरस्य जगतः कारणम् इति उक्तं। तर्हि मृतवत् अस्यापि अनित्यत्व प्रसंग स्यात्। यथा घटपटादीनाम् अनित्यत्वं जगति वर्तते, तद्वत् अखिलाधारस्य जगतः कारणत्वेन ब्रह्मणस्य स्वीकारे अस्यापि ब्रह्मणः अपि अनित्यत्व प्रसंग स्यात्। अनित्यत्व आशंका निवारणार्थम् अत्र सदिति दलं योजितं वर्तते। तथा च जडत्व शंका निवारणार्थम् अत्र यथा पूर्वमुक्तं जडत्व प्रसंगः यदि आत्मनः चैतन्य स्वरूपं न उच्यते, नैयायिकानां यथा आत्मा गुणः धर्मः इतिवत् स्वीक्रियते, तर्हि अत्र जडत्व प्रसंगः भवति। तन्निवारणार्थम् अत्र चिदिति चिद्रूपं चिन्मात्रं स्वयं चैतन्यं स्वयं प्रभा इति एतादृशं नानाविध विशेषणैः ब्रह्मणः निरूपणं कृतं वर्तते अत्र। एवञ्च को अर्थः भवति, सच्चिदानन्दम् अखण्डं सच्चिदानन्दम् अवाङ्मनसगोचरम् एतादृशं यत् ब्रह्म वर्तते तम अभीष्ट सिद्धये अहम सदानंदः प्रार्थये। अभीष्ट सिद्धये विघ्न निर्विघ्न परिसमाप्ति यथा भवेत् ग्रंथस्य तथा आरंभं करोमि इति अखंडम सच्चिदानंदम अवाङ्मनसगोचरम आत्मानमखिलाधारम आश्रये अभीष्ट सिद्धये इत्यस्य अर्थः। हिंदी में कुछ बोलते हैं सच्चिदानंद जो कि अखंड है, चित स्वरूप है, आनंद स्वरूप है और अखिलाधार है। ऐसे विशेषण युक्त ब्रह्म का निरूपण सदानंद जी के द्वारा, जो कि वेदांत सार के ग्रंथकर्ता हैं, उनके द्वारा दिया जा रहा है। तो यहाँ पे अखंड का अर्थ बताया गया, जो कि खंड रहित है, द्वैत रहित है, अद्वैत है। सच्चिदानंद सर्वदापि विद्यमान, सभी जगह विभु रूप से और स्वयं प्रकाश है, स्वयं चैतन्य, स्वयं प्रभा है जो, और चिन्ह रूप है, आनंद स्वरूप है, जिस आनंदों को प्राप्ति करने के लिए सभी योगी गण
और बुद्ध जीव जो हैं प्रयास में रहते हैं सदा सर्वदा, जो कि किसी भी इंद्रियों से जिनका ग्रहण नहीं हो सकता है, मन उस परमात्मा तक पहुंच नहीं सकता, वाणी उनका वर्णन नहीं कर सकती, चक्षु उन्हें देख नहीं सकता, इस प्रकार के जो अवांग मनस अगोचर भगवान हैं परमात्मा, जो कि अखिल आधार हैं, अखिल जगत के आधार हैं, ऐसे आत्मा अर्थात परमात्मा को मैं आश्रय लेता हूँ, उनकी शरण में जाता हूँ और इस ग्रंथ का आरंभ करता हूँ। तो ये रहा मंगलाचरण वेदांत सार का। अल्पारंभ क्षेमकरः इति न्यायेन अद्यतनीनं व्याख्यानं यद्वर्तते एतावता एव। श्वः पुनः नूतन विषयं स्वीकृत्य अजस्रयोगपीठ माध्यमेन अपि च संस्कृत प्रदेश यूट्यूब चैनल द्वारा किंचित यथामति निरूपितुं प्रयत्नं करोमि। आप सभी से मेरा ये निवेदन है कि संस्कृत प्रदेश यूट्यूब चैनल से को आप सब्सक्राइब करें और बहुत प्रकार के व्याकरण, वेदांत, योग, ऐसे बहुत से विषय हमारे बड़े बड़े आचार्य वो इस माध्यम से अपना कार्यक्रम यहाँ रखते हैं और ज्ञान धारा ऐसे ही निरंतर चलती रहती है, तो आप इनका लाभ उठा सकते हैं। ये सब बोलते हुए मैं अपने वाणी को विराम करता हूँ। अखंडम सच्चिदानंदम वांग मनसगोचरम आत्मानमखिलाधारमाश्रये भीष्ट सिद्धये।